ನಮಸ್ತೆ ಸ್ನೇಹಿತರೆ ವಿನಾಯಕ ಅಷ್ಟೋತ್ತರ ವಿನಾ ॐ स्कन्दाग्रजाय नमः ॐ अव्यायाय नमः ॐ पोताय नमः ॐ तक्षाय नमः ॐ अत्यक्षाय नमः ॐ द्विजप्रियाय ॐ वाणीप्रदायकाय नमः ॐ सर्वसिद्धिप्रदाय नमः ॐ शर्वतनाय नमः ॐ शप्रियाय नमः ॐ सर्वात्मकाय नमः ॐ सृष्टिकर्ते नमः सिद्धिबुद्धिप्रदाय नमः ॐ शान्ताय नमः ॐ ब्रह्मचारिणे नमः ॐ गजाननाय नमः ॐ द्वैमातुराय य नमः ॐ भक्तविघ्नविनाशनाय नमः ॐ एकदन्ताय नमः ॐ चतुर्बाहवे नमः ॐ चतुराय ॐ शूर्पकर्णाय नमः ॐ अरये नमः ॐ ब्रह्मविरुद्धमाय नमः ॐ काव्याय नमः ॐ ग्रहपतये य नमः ॐ चण्डाय नमः ॐ गुणातीताय नमः ॐ निरञ्जनाय नमः ॐ अकल्मषाय नमः ॐ स्वयंसिद्धाय ितपदाम्बुजाय नमः ॐ बीजापुरपदसत्ताय नमः पीतभयाय नमः ॐ गदिने नमः ॐ चक्रिणे नमः ॐ इक्षुचापद्रुते नमः ॐ श्रीदाय नमः ॐ ्रे नमः ॐ जटिलाय नमः ॐ चन्द्रचूडाय नमः ॐ अमरेश्वराय नमः ॐ नागयज्ञोपवीतवते नमः कलिकल्मषनाशनाय नमः ॐ स्थूलकण्ठाय नमः ॐ स्वयंकर्त्रे नमः ॐ सामकोशप्रियाय नमः ॐ अग्रण्याय नमः ॐ धीराय नमः ॐ वागीशाय नमः ॐ सिद्धिदायका पापहारिणी नमः ॐ समाहिताय नमः ॐ आश्रितश्रीकराय नमः ॐ सौम्याय नमः ॐ यकाय नमः ॐ शान्ताय नमः ॐ अच्युत्ताचाय नमः ॐ कैवल्याय नमः ॐ सच्चिदा दयायुताय नमः ॐ दान्ताय नमः ॐ ब्रह्मद्वेषविवर्जिताय नमः ॐ प्रमत्तदैत्यभयदाय नमः ॐ व्यक्तमूर्तये नमः मूषकवाहनाय नमः ॐ रमार्जिताय नमः ॐ विधये नमः ॐ श्रीकण्ठाय नमः ॐ गजाननाय नमः ॐ ष्टाय नमः ॐ दष्टाय नमः ॐ प्रसन्नात्मने नमः ॐ स ಸ್ನೇಹಿತರೆ ಈ ವಿಡಿಯೋ ಇಷ್ಟವಾದಲ್ಲಿ ಲೈಕ್ ಶೇರ್ ಆ್ಯಂಡ್ ಕಾಮೆಂಟ್ ಮಾಡಿ ಮುಂದಿನ ವಿಡಿಯೋಸ್ಗಳಿಗಾಗಿ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಧನ್ಯವಾದಗಳು